अथ घोरकष्टोद्धरणस्तोत्र। श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदस्तास्मान् पाहि देवादिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते। त्वं नो माता त्वं पिता त्वं धिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारन्नो वीक्षैषास्तजूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देवत्वं शरण्योऽकहर्ता। कुर्वत्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देवि भुक्तिं च मुक्तिं। भावासक्तिश्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीवासुदेवानन्दसरस्वतीस्वामिविरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम्।